नमो नमः सद्गुरुपादुकाभ्याम् ओम शांति शांति शांति। अस्मिन् दिने वक्तव्यः विषयः एषः। यद्यपि शंकर भगवत् पूज्यपादाचार्याः त्वीयं शांकर भाष्यं कृतवन्तः, तथापि तस्य शांकर ब्रह्मसूत्र भाष्यस्य उपरि अनेके व्याख्यानकाराः अनेकानि विविधानि व्याख्यानानि रचितवन्तः सन्ति। तं विषयमधिकृत्य किञ्चित् वक्तुमिच्छामि। अनेकेषां सामान्य साधकानां मनसि एषः संशयः जायते। किमिति? किं वेदान्तेषु अपि काचित् देवता उपास्यत्वेन उपदिश्यते वा? सामान्यतः जनानां मनसि वेदान्तः इत्युक्ते पूजाराधनक्रमः, जपानुष्ठानक्रमः, होमहवनादिक्रमः, अयमेव वेदान्तः। तर्हि ब्रह्मसूत्रभाष्ये भगवता शंकराचार्येण का वा देवता प्रतिपादिता? किं सरस्वती देवता अथवा लक्ष्मी देवता अथवा नारायणः अथवा गणेशः अथवा सुब्रह्मण्यः अथवा अन्यः? का वा देवता, को वा देवः अत्र भगवता शंकराचार्येण ब्रह्मसूत्रभाष्येषु भगवद्गीता भाष्ये उपनिषद्भाष्येषु वा प्रतिपादितः अस्ति इति अनेकेषां जनानां मनसि संशयः जायते। अतः उत्तरमिदम्। अत्र शंकर भगवत् पूज्यपादाचार्यैः लिखितेषु प्रस्थानत्रय भाष्येषु देवता विशेषाराधन विचारः नैव आगच्छति। किं सूर्यः आराधितव्यः इति पृष्टे सः विषयान्तरं भवति। अत्र पूजा विचारो वा जप विचारो वा ध्यान विचारो वा अथवा होम हवनादि विचारो वा नैव आगच्छति। केवलं तत्त्वमसि अहं ब्रह्मास्मि इत्यादि वाक्येषु यत् परं ब्रह्म उपदिष्टमस्ति तस्य परस्य ब्रह्मणः स्वरूपं किं? कथं वा अयं जीवः परमार्थतः ब्रह्मस्वरूप एवास्ति इति अत्र वेदान्तेषु विचारः क्रियते। तथैव अनेके जनाः मन्यन्ते अद्वैत वेदान्तमिति वदन्ति खलु। अद्वैत वेदान्तं नाम किम्? अद्वैतमित्युक्ते सर्वमिदं जगत् यद्दृश्यते तन्नास्ति वा अस्ति वा? यदि जगद्विद्यते जगता सह भगवान् ब्रह्म प्रपञ्चः इति द्वैतं भवति वा इति च अनेके संशयाः साधकानां मनसि प्रादुर्भवन्ति। तेषां सर्वेषां संशयानां परिहारार्थं एतेषाम् आक्षेपाणां समाधानार्थम् अत्र प्रस्थानत्रय भाष्येषु विद्यमानानि वाक्यानि स्वीकृत्य विचारः क्रियते। तथा च विशेषतः एतावत् पर्यन्तं चतुर्विध व्याख्यानानि प्रदर्शितानि। प्रथमतः सूत्रकाराः। के ते सूत्रकाराः? भगवान् बादरायणः, भगवन्तः बादरायणाचार्याः वेदान्त सूत्रकाराः। तेषां सूत्राणाम् उपरि भगवत्पादाः शंकराचार्याः भाष्याणि लिखितवन्तः। शंकर भगवत् पूज्यपादाचार्याः वेदान्त भाष्यकाराः तथा भगवन्तः सुरेश्वराचार्याः शंकर भगवत् पूज्यपादाचार्याणां साक्षात् शिष्याः बृहदारण्यक भाष्यस्य उपरि वार्तिकं लिखितवन्तः। सूत्रकारः, भाष्यकारः, वार्तिककारः। तदनन्तरं तेषां त्रयाणां तात्पर्यं दर्शयितुम्
अनेकानि व्याख्यानानि लिखितानि सन्ति। एवं चत्वारः क्रमाः सन्ति खलु, सर्वाण्यपि एतानि स्वीकृत्य को वा साधुः मार्गः, कथं वा व्याख्यानकाराः भाष्यप्रस्थानात् भिन्नतया वदन्ति इत्यादि अनेके विचाराः अत्र प्रतिपाद्यन्ते। तथा च अस्यां सञ्चिकायां प्रधानतः ब्रह्मज्ञानस्य फलं किम् अथातो ब्रह्मजिज्ञासा इति प्रथमं सूत्रम्। ब्रह्मणः जिज्ञासा कर्तव्या इति भगवान् शङ्करः लिखति। तस्मिन् परस्मिन् ब्रह्मणि जिज्ञासिते सति विज्ञाते सति किं प्रयोजनं, किं स्वर्गप्राप्तिः अथवा ब्रह्मलोकप्राप्तिः अथवा धनप्राप्तिः अथवा आरोग्यप्राप्तिः इति च जनाः पृच्छन्ति। अत्र वेदान्तेषु केवलं मोक्षविचारः उपस्थाप्यते। ब्रह्मज्ञानेन प्राप्तेन स्वर्गप्राप्तिर्न भवति। स्वर्गः, ऐश्वर्यं, धनम्, आरोग्यं, यशः इत्यादीनाम् एकं नामधेयम् अभ्युदयः इति। यः मुमुक्षुः अभ्युदय मार्गात् निर्विण्णः विरक्तः तं प्रति वेदान्ताः आत्मज्ञानम् उपदिशन्ति। तस्माद्धेतोः अत्र ब्रह्मसूत्र भाष्ये सम्यक् अधीते सति किं वा प्रयोजनमिति पृष्टे सद्यः प्रयोजनं सद्यः फलं स एव मोक्षः। मोक्षः मुक्तिः अमृतत्वं कैवल्यं। किं वा तत् पराशान्तिः परमं सुखं मोक्षः इति। एवम् अनेके विचाराः अत्र अन्तर्जाल पाठक्रमे उपदिश्यन्ते। यथा सर्वेपि जिज्ञासवः यत्र कुत्रापि ते वर्तन्ताम्, गृहे वा वर्तन्ताम्, अरण्ये वा वर्तन्ताम्, अथवा कार्यालये वा वर्तन्ताम्, अथवा मार्गमध्ये वा वर्तन्ताम्, ते सर्वेपि अन्तर्जाल साहाय्येन इंटरनेट साहाय्येन यदि एतान् विचारान् सम्यक् जानन्ति तेषां मनसि शान्तिर्जायते, तेषां मोक्षः अवश्यं प्राप्यते। तथा च अद्वैत वेदान्त सिद्धान्तस्य स्वारस्यं तात्पर्यं च सम्यक् यथा ज्ञायेत तथा कर्तव्यमिति उद्देशेन अत्र अन्तर्जाल पाठक्रमः प्रारब्धः अस्ति। तेन पाठेन सर्वेषां ज्ञानं भवतु, सर्वेषां पूर्णं भवतु, सर्वेषां शान्तिर्भवतु, लोककल्याणमेव भवति भवतु इत्युद्देशेन पाठः आयोजितः इत्युक्त्वा विरमामि। सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्ति शान्ति शान्तिः।